मधु वातारुतायते मधु क्षिरन्ति सिन्धवः माध्वे सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्दुरज मधु मानव वनस्पतिर्मधुर्मागमसूर्यः माध्वीर्घावो भवन्तु नः। ओम श्री सत्यसाम शिवदेवताभ्यो नमः। इति मधुस्नापयुक्त अय्या मधु तरवात तेने సారీ తేనె చక్కెర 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 తేనె మొత్తం పాలు తప్ప అన్నీ పోసేయండి. ఓ మధు వాతారుతాయతే మధు క్షిరంతి సింధవః మాధ్వీ సంతోషదేః మధు నక్తముతోషసి మధుమత్పార్దమురజ మధు మానో వనస్పతిర్మధుర్మాగం అయ్యా మధు మానో వనస్పతిర్మధుర్మాగం అస్తు సూర్యః మాధ్వీర్ఘావో భవంతు నః। ओम श्री सत्यसाम शिवदेवताभ्यो नमः। इति मधुस्नापयुक्त तदा शर्करेण स्वादुः पवस्य दिव्याय स्वादुरिन्द्राय जीवसे स्वादुर्मित्राय अरुणाय बृहस्पते मधुर्मागमधाभ्यः। ओम श्री सत्यसाम शिवदेवताभ्यो नमः। इति शर्करेण स्नापयामि। ओम स्वादुः पवस्य दिव्याय स्वादुरिन्द्राय जीवसे स्वादुर्मित्राय अरुणाय बृहस्पते मधुर्मागमधाभ्यः। इति शर्करेण स्नापयामि। तदः अम्मा चक्कर तर्वात मन पन्नीरु। ओम स्वादुः पवस्य दिव्याय स्वादुरिन्द्राय जीवसे स्वादुर्मित्राय वरुणाय बृहस्पते मधुर्मागमधाभ्यः। इति शर्करेण स्नापया। ओम नमः शिवाय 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 ओम नमः शिवाय। सत्यसांब शिव महाराज की जय। श्री सत्यसांब शिव महाराज की जय। श्री सत्यसांब शिव महाराज की पन्नीर श्री सत्यसांब शिव महाराज। ओम अघोरेभ्यो धघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो पनीर ఎక్కువ వేయకండి ఒక్క చుక్కే। या फला नीर्या या फला या पुष्प या अश्वपुष्पिनी बृहस्पतिर्दधातु मुंग्यस्त्वगं हसः। ओम श्री सत्यसाम शिवदेवताभ्यो नमः। इति नारिकेलोदकेन स्नापयामि। तदः अय्या తర్వాత మామిడి అరటిపండ్లు కూడా ఉన్నాయిగా ముందు అరటిపండు పెట్టేసేయండి తర్వాత మామిడి పండు గుజ్జు వేసేయండి। ఓం యా ఫలా నీర్య యా ఫలా యా పుష్ప యా పుష్పం బృహస్పతి దదా ముంగ్యస్తకం అసహ। ఓం ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే రుద్రమన్యోతో తైషవే నమః। नमस्ते अस्तु धन्वने बाहुभ्याम उदते नमः। यात इषु शिवतमा शिवं बभूवते तनुः शिवाशरव्याय तवतया नो रुद्रमणय यात रुद्रशिवा तनूरा घोरा पापकाशिनी तयानस्तनवाशन्त मया गिरिशन्तापि चाकशीः यामिषुं गिरिशन्त हस्ते बिभर्षस्तवे बामित्तक बिस्कट् रुद्दण्डि यामिषुं गिरिशन्त हस्ते बिभर्षस्तवे शिवांगिरित्रतांगुरु माहिंगसेह पुरुषं जगत् शिवेन वत्ससात्वा गिरिशाच्छा वधामसे यथानः सर्वमिज्जगज्जक्ष्मुखं सुमनासत् अध्यवोचतति वक्तो प्रथमो धैव्याभिषक् अहेङ्गिश्च सर्वान् जम्बयन् सर्वास्य आदान्यः असव्यस्तामृतो बभ्रुस्सु मङ्गलः ये चेमागरुद्राभितो दिक्षुः श्रितास हर्षशो वैशाखं हेडयिमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उदयनं गोपा अदृशन् अदृशन्नुदार्यः उदयनं विश्वाभूतानि सदृष्टो मृडायातिनः नमस्ते अस्त्वाय धायान तथा दृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव तन्वने परिचय तन्वने हितरस्मानुनक्तु विश्वतः अधो ये इषुधिस्तवारे अस्मिन्नदेहितम्। ओ नमो अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम हिरण्यबाहवे सेनान्य दिशांच पते नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पते नमो नमो नमः सस्पिंझराय त्रिशीमते पदीनां पते नमो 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 बब्लुषाय दिव्यादिनेन्नां पते नमो नमो हरिकेशाय
पवीतिने पुष्टानां पते नमो नमो भवस्य हैत्यै जगतां पते नमो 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 रुद्राय ते तामिने क्षेत्राणां पते नमो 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 सूताय हन्त्य वनानां पते नमो नमो रोहिताय स्थपते वृक्षाणां पते नमो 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 मन्त्रिणे वाणिजाय कक्षाणां पते नमो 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 भुवन्तये वारिवस्क्रे औषधीनां पते नमो नमो उच्चैर्घोषाय क्रन्दयदेपदीनां पते नमो नमः नमः सहमानानि व्याधिनव्याधिनीन्नां पते नमो नमो ककुभा निषङ्गिने स्तेनानां पते नमो नमो निषङ्गिने शुधिमते तस्कराणां पते नमो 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 पञ्चदे परिपञ्चदे स्थायूनां पते नमो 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 सृकाविभ्यो जिगांसभ्यो उष्णतां पते नमो नमो सिमभ्यो वक्त्रं चरद्भ्यः प्रकृतानां पते नमो नमो उष्णीशिने गिरिचराय कुलज्ञानां पते नमो नमः ओम इषमभ्यो तन्वानिभ्यः शमो नमः तन्वानेभ्यः वृद्धदानेभ्यः शमो नमो ऐच्छभ्यो विसृजभ्यः शमो नमः सद्यो विद्युद्भ्यः शमो नमः आसीनेभ्यः शयानेभ्यः शमो नमो भङ्गिष्ठेभ्यः निषादेभ्यः शमो नमः सभाभ्यः सभापतिभ्यः शमो नमः श्वेभ्यः श्वपतिभ्यः शमो नमः ओ नमः विहादिनीभ्यः विविध्यन्तीभ्यः शमो नमो गुणाभ्यः स्त्रुगं हतिभ्यः शमो नमो गुरुत्सेभ्यः गुरुत्सपतिभ्यः शमो नमो व्रातेभ्यः व्रातपतिभ्यः शमो नमो गणेभ्यः गणपतिभ्यः शमो नमो विरूपेभ्यः विश्वरूपेभ्यः शमो नमो महद्भ्यः शमो नमो रतिभ्यः रथेभ्यः शमो नमो रथेभ्यः रथपतिभ्यः शमो नमो विरूपेभ्यः विश्वरूपेभ्यः शमो नमो सेनाभ्यः सेनानिभ्यः शमो नमो नमो महद्भ्यः शमो नमो रतिभ्यः क्षत्रुभ्यः शृङ्गहितृभ्यः शमो नमो कुलालेभ्यः कर्मारेभ्यः शमो नमो भङ्गिष्ठेभ्यः निषादेभ्यः शमो नमो नमः ईशकृभ्यः तन्वकृभ्यः शमो नमः मृगेभ्यः श्वनिभ्यः शमो नमः श्वभ्यः పదిభ్యः శమో నమః. అయ్యా పళ్ళన్నీ అయిపోయినాయా? ఆ మిగిలిన పాలు సన్నదార పోస్తుండండి. ఓం నమో భవాయ చ రుద్రాయ చ నమః శర్వాయ చ పశుపతే చ నమో నీలగ్రీవాయ చ శితికంఠాయ చ. नमो भवाय च रुद्राय च नमः शर्वाय च पशुपते च नमो नीलग्रीवाय शितिकण्ठाय च नमो कपर्धिने च विप्तकेशाय च नमो सहस्राक्षाय च शतधन्वने च नमो मीडुष्टमाय च यशुधिमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेशे च नमो रुद्धाय च समृद्धिने च नमो अघ्रियाय च प्रथमाय च नमो आशवेचाजिराय च नमः शीघ्राय च शीभ्याय च नमो ऊर्म्याय च कल्याय च नमः श्लोतस्याय च अन्याय कक्षा नमः श्रवाय प्रश्नाय नमः आशनाय च आश्रयते नमः शूराय च अभिन्दिने च वरूधिने च नमः बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्दुभ्याय च हनन्याय च नमः धृष्णवे च प्रपुषाय च नमः धूताय च प्रथाय च नमः निषङ्गिने च शुधिमते च नमः स्थीक्ष्लेशवे च आयुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुध्याय च पठ्याय च नमः काक्षाय च वीप्याय च नमः सोध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः वर्षाय च वर्षाय च नमः मेघ्याय च विद्युत्याय च नमः ईध्र्याय तप्याय च नमः वास्तव्याय च वास्तुपाय च नमः स्थीक्ष्लेशवे चादने च नमः स्वायुधाय सुधन्वने च नमः श्रुध्याय पट्याय च नमः काक्षाय च वीप्याय च नमः सोध्याय सरस्याय च नमो नाध्याय च वैशन्ताय च नमः वर्षाय च नमः मेघ्याय च विद्युत्याय च नमः ईध्र्याय तप्याय च नमः वास्तव्याय च वास्तुपाय च हरों हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय चारणाय च नमः शंगाय च पशुपते च नमः उग्राय च भीमाय च नमः अग्रे वधाय च धूरे वधाय च नमः हंत्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च शंभवे च मयो भवे च नमः शंकराय च महेश्वराय च नमः शिवाय च